ॐ अथ श्री सुब्रह्मण्यपञ्चरत्नस्तोत्रम्। षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव। षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव। षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव। षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये।
सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव
सडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव सडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव सडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव सडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोरा हवशोभमानं सुरोत्तमं शक्तिधरं कुमारं
सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव षडाननं चन्दनलेपिताङ्गं महोरथं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवविनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यमीष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव इति श्री सुब्रह्मण्य पंचरत्न स्तोत्रम् सम्पूर्णम्।